अध नवमोऽध्यायः। सूत उवाच यदा विनिर्गता निद्रा देहात् तस्य जगद्गुरोः नेत्रस्य नासिका बाहुर्हृद्दीयेभ्यस्तयोरसः निःसृत्य गगने तत्स्थौ तामसी शक्तिरुत्तमा उदतिष्ठ जगन्नाथो जृम्भमाणः पुनः पुनः तदा पश्य स्थितं तत्र भयस्त्रस्तं प्रजापतिम् उवाच च महातेजा मेघगम्भीरया गिरा विष्णुरुवाच किमागतोऽसि भगवत् सम्पश्यत्वाद्य पद्मज कस्माच्छिन्दारुषि भयाकुलितमानस ब्रह्मोवाच त्वत्कर्णमलजौ देव दौत्यौ च मधुकैडभौ हन्तुं मां समुपायातौ घोररूपौ महाबलौ भयातयो समायाद त्वत्तः समीपं जगत्पदे त्राहि मां वासुदेवाभ्य भयत्रस्तं विचेतनं विष्णुरुवाच तिष्ठाद्य निर्भयो जाद तौ हनिष्याम्यहं किल युद्धाय जग्मधुर्मूढौ मत्समीपं गतायुषौ सूत उवाच एवं वदति देवाशे दानवौ तौ महाबलौ विजिन्वानावजं चोभौ सम्प्राप्तौ मदगर्वितौ निराधारौ जले तत्र संस्थितौ विगतज्वरौ तावूच दुर्मदो मत्तौ ब्रह्माणं मुनिसत्तमाः पलायित्वा सन्निधावस्य किं तदः युद्धं कुरु हनिष्यावः पश्यदोऽस्यैव सन्निधौ पश्चादेहं हनिष्यावः सर्पभोगो परिस्थितं त्वमद्य कुरु सङ्ग्रमं दास्योऽस्मीदिच्छवाद्वदः चत्रा त्वावचनं विष्णुर्तावुवाच जनार्दनः कुरुदां समरं कामं मया दानवपुङ्गवौ हरिष्यामि मदं चाहं युवयोर्मत्तयो किल आगच्छदं महाभागौ श्रद्धा चेद्वं महाबलौ श्रुत्वा त्वज्जवनं स्वभौ क्रोधव्याकुलकोचनौ निराधारौ जलस्थौ च युद्धोद्युक्तौ बभूवधुः मधुश्च कुपितस्तत्र हरिणा सकसंयुगं कर्तुं प्रचलितस्तूर्णं कैटभस्तु तदा स्थितः बाहुयुद्धं तयोरासीत् मल्लयोरिव मत्तयोः श्रान्तो मदौ कडैबस्तु सङ्ग्रामं मकरो तदा पुनर्मधु कैडभश्च युयुधादे पुनः पुनः बाहुयुद्धेन रागान्तौ विष्णुना प्रभविष्णुना प्रेक्षकस्तु तदा ब्रह्म देवी चैवान्तरीक्षगा न मम्लदुस्तदा तौ तु विष्णुस्तु म्लानिमाप्तवान् पञ्चवर्षसहस्राणि यदा जातानि युध्यदा हरिणा चिन्तितं तत्र कारणं मरणं तयोः पञ्चवर्षसहस्राणि मया युद्धं कृतं किल न श्रान्तौ दानवौ घोरौ श्रान्तोऽहं चैतदद्भुतं क्व गतं मे बलं गौरं शस्वाचेमावनामयौ किमत्र कारणं चिन्त्यं विचार्य मनसा त्विह इति चिन्तापरं दृष्ट्वा हरिं हर्षपरावृभौ ऊचुस्तौ मदोन्मत्तौ मेघगम्भीरनिस्वनौ तव नो चेद्बलं विष्णो यदि श्रान्तोऽसि युद्धतः ब्रूहि सासोऽसि वा नूनं कृत्वा शिरसि चाञ्जलिं नो चेद्युद्धं कुरुष्वाद्य समर्थोऽसि महामदे हत्वा त्वां निहशिष्याव पुरुषं चतुर्मुखं श्रुत्वा तद्भाषितं विष्णोर्तयो तस्मिन् महाददौ उवाच वचनं श्लश्नं सामपूर्वं महामनाः हरिरुवाच श्रान्ते भीदे त्यक्तशस्त्रे पतिते बालके तदा प्रकरन्ति न विरास्ते धर्म एष सनातनः पञ्चवर्षसहस्राणि कृतं युद्धं मया त्विह एकाहं भ्रातरौ वाच बलिनौ सदृशौ तदा कृतं विश्रमणं मध्ये युवाभ्य च पुनः पुनः तदा विश्रमणं कृत्वा युध्येऽहं नात्र संशयः तिष्ठदा हि युवां तावत् बलवन्तौ मदोत्कडौ विश्रमाहं करिष्यामि युद्धं वा न्यायमार्गतः सूत उवाच इति श्रुत्वा वजस्तस्य विश्रबद्धौ दानवोत्तमौ संस्थितौ दूरतस्तत्र सङ्ग्रामे कृतनिश्चयौ अधिदूरे च तौ दृष्ट्वा वासुदेवश्च दुर्भुजः दध्यौ च मनसा तत्र कारणं मरणे तयोः चिन्तनाज्ञानमुत्पन्नं देवी दत्तवरा बुभौ कामं वाञ्छितमरणौ नम्मम्लत्तुरतस्त्वदौ व्यधा मया कृतं युद्धं श्रमोऽयं मे व्यधा कृतः करोमि च कथं युद्धम् एवं ज्ञात्वा विनिश्चयम् अकृते तत्तदा युद्धे कथमेतौ गमिष्यत मानविशानं विनाशं दुःखितौ नित्यं दानवो वरदर्पितौ भगवत्या वरो दत्त तया सोऽभिच्छ दुर्घटः मरणं चेचया कामं दुःखितो विनवाञ्छति
रोगग्रस्तोऽपि दीनोऽपि न मुहूर्षति कश्चन कथं चेमौ मदोन्मत्तौ मूर्तौ कामौ भविष्यतः नन्वदौ शरणं यामि विद्यां शक्तिं सुकामदां विना तया न सिद्ध्यन्ति कामा संहृक् प्रसन्नया एवं सञ्चिन्त्यमानस्तु गगने संस्थितां शिवाम् अपश्यद् भगवान् विष्णु योगनिद्रां मनोहरां कृताञ्जलिरमेयात्मा तां च तुष्टावयोगवत् विनाशाय तयोस्तत्र वरदां भुवनेश्वरं विष्णुरुवाच नमो देवि महामाये सृष्टिसंहारकारिणि अनादिनिधने चण्डि भुक्तिमुक्तिप्रदे शिवे न ते रूपं विजानामि सगुणं निर्गुणं तदा चरित्राणि कुतो देवि सङ्ख्यातीतानि यानि ते अनुभूतो मया तेद्य प्रभावश्चादिदुर्घटः यदहं निद्रया लीनः सञ्जातोऽस्मि विचेतनः ब्रह्मणा चादियत्नेन बोधितोऽपि पुनः पुनः न प्रबुद्ध सर्वदाहं सङ्गोचितः षडीन्द्रयः अचेतनत्वं सम्प्राप्तः प्रभावा तव चाम्बिके त्वया मुक्तप्रबुद्धोऽहं युद्धं च बहुधा कृतं श्रान्तोऽहं न च तौ श्रान्तौ त्वया दत्तवरौ वरौ ब्राह्मणं जन्तुमायातौ दानवौ मदगर्वितौ आहूतौ च मया कामं द्वन्द्वयुद्धाय मानदे कृतं युद्धं महाघोरं मया ताभ्यां महार्णवे मरणं वरदानं ते ततो ज्ञातं महाद्भुतं ज्ञात्वाहं शरणं प्राप्त त्वामद्य शरणप्रदां साहाय्यं कुरु मे मात किन्नोऽहं युद्धकर्मणा दृप्तो तौ वरदानेव तव देवार्तिनाशने हन्तुं मामुद्यादौ पापौ किं करोमि यामि च इत्युक्ता सा तदा देवी स्मितपूर्वमुवाचः प्रणमन्दं जगन्नाथं वासुदेवं सनातनं देवदेव हरे विष्णु कुरु युद्धं पुनः स्वयं वञ्चयित्वा त्वमिवौ शूर्यौ हन्तव्यौ च विमोहितौ मोहयिष्याम्यहं नूनं दानवो विक्रयादृशाम् जहि नारायणाशु त्वं मम माया विमोहितौ तत्रुच्युत्वा वचनं विष्णुर्तस्या प्रीतिरसान्वितं सङ्क्रमस्थलमासाद्य तस्थौ तत्र महार्णवे तदा यातौ च तौ वीर्यौ युद्धकामौ महाबलौ वीक्षौ विष्णुं स्थितं तत्र हर्षयुक्तौ बभूवधुः तिष्ठ तिष्ठ महाकाय कुरु युद्धं च दुर्भुज देवादीनौ विदित्वाद्य नूनं जया पराजयौ सबलो जयमापानो दैवा जयदि दुर्बलः सर्वथैव न कर्तव्यौ हर्षशोकौ महात्मनां पुरा वै बहवो दैत्या जिता दानववैरिणा अधुना चानयो सार्धं युद्धमानः पराजितः सूत उवाच इत्युक्त्वा महाबाहु युद्धाय समुपस्थितौ वीक्ष विष्णुर्खदानाशु मुष्टिनाब्धुर्कर्मणा ताप्यति बलात्तम जग्नतुर्मुष्टिना हरिम् एवं परस्परं जातं युद्धं परमदारुणं युध्यमानौ महावीरौ सृष्ट्वा नारायणस्तदा अपश्यत् समुखं देव्याः कृत्वा दीनादृशं हरिः तं वीक्ष्य तादृशं विष्णुं करुणारसंयुधं जखासातीव ताम्राक्षी वीक्षमाणो तदासुरौ तौ जखानौ कडाक्षैश्च कामबाणैरिपापरैः मन्दस्मितयुतैः कामं प्रेमभावयुतैरनु दृष्ट्वा मुहुतौ तु पापौ देव्या वक्त्रं विलोकयन् विशेषमिति तन्मन्वानौ कामबाणादिपीडितौ वीक्षमाणौ स्थितौ तत्र तां देवी विशदप्रभाम् हरिणाभिच्चस्तदृष्टं देव्या तत्र चिकीर्षितं मोहितौ तौ परिज्ञाय भगवान् कार्यवित्तमक उवाच तौ हसन् श्लष्णं मेकगम्भीरया गिरा वरं वरयदां वीरौ युवयोर्योऽभिवाञ्छितः ददामि परमप्रीतो युद्धेन युवयो किल दानवाबहमो दृष्टा युध्यमानो मया पुरा युवयो सदृशः कोऽपि न दृष्टो न च वै श्रुतः तस्मात्तुष्टोऽस्मि कामं वै निस्तूलेन बलेन च भ्रात्रा च वाञ्छितं कामं प्रयच्छामि महाबलौ तत्रुत्वा वचनं विष्णु साभिमानौ स्मरातुरौ वीक्षणमाणो महामायां जगनानन्दकारिणीं तमुचस्तुश्च कामार्तौ विष्णुं कमललोचनौ हरेण या जगावां त्वं किं दातुमिच्छसि ददाव तुभ्यं देवेश दादारौ नौ च याजकौ प्रार्थाय त्वं ऋषिकेश मनोभिलक्षितं वरं तुष्टौ स्वस्तव युद्धेन वासुदेवोद्भुतेन च तयोस्त्वद्वचनं श्रुत्वा प्रत्युवाच जनार्दनः भवेतामद्य वे तुष्टौ मम वद्यावुभावपि
सूत उवाच तच्छ्रुत्वा वचनं विष्णोर्दानवौ चातिविस्मितौ वञ्चितविधिमान्वानौ तस्तदुशोकसंयुतौ विचार्य मनसा त्वौ दानवौ विष्णुमुच्चदुः प्रेक्ष्य सर्वं जलमयं भूमिं स्थलविवर्जितं हरेयोऽयं वरो दत्त त्वया पूर्वं जनार्दन सत्यवागसि देवेश देहि तं वाञ्छितं वरं निर्जले विपुले देशे हनस्व मधुसूदन वद्यावांवतो भवदः सत्यवाग्भव माधव स्मृत्वा चक्रं तदा विष्णु तावुवाच हसन् हरिः हन्मध्यगं महाभागो निर्जले विपुले स्थले इत्युक्त्वा विदेव देवेश ऊरु कृत्वा दिविस्तरौ दर्शयामास तत्र निर्जलं चज्जलोपरि नास्त्यत्र दानवौ वारी शिरसि मुञ्जदामिह सत्यवागहमद्यैव भविष्यामि च वां तदा तदा कर्ण्यवजस्तस्त्यं विजिन्त्य मनसा च तौ वर्धयामास्तदुद्देहं योजनानां सहस्रगं भगवान् द्विगुणं चक्रे जघनं विस्मितौ तदा शीर्षे सन्दददां तत्र जघने परमाद्भुते रदाङ्गेन तदा छिन्ने विष्णुना प्रभविष्णुना जगनोपरि वेगेन प्रकृष्टः शिरसि तयोः गतप्राणौ तदा जातौ दानवौ मधुकैटभौ सागरः सकलो व्यात तदा वै मेधसा तयोः मेदिनी तदो जातं नाम प्रत्यात् सबन्धदक अभक्ष्या मृत्तिका तेन कारणेन मुनीश्वराः इति व कथितं सर्वं यत्पृष्टोऽस्मि सुनिश्चितं महाविद्या महामाया सेवयीना सदा बुधैः आराध्या परमाशक्तिः सर्वैरविसुरासुरैः नादपरतरं किञ्चिदधिगं भुवनत्रयेः सत्यं सत्यं पुनः सत्यं वेदशास्त्रार्थनिर्णयः पूजनीया पराशक्तिर्निर्गुणा सगुणाधवा इति श्रीदेवी भागवते प्रथमस्कन्धे नवमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द